నమస్కారం. ఆర్వీఆర్ టీవీకి స్వాగతం. వేదారణ్యం శ్రీ వెంకటేశ్వర వేద విద్యాలయం వారి వేద సంవర్ధని పంచమ వార్షికోత్సవ వేడుకలు జనవరి 29వ తేదీ నుంచి ఫిబ్రవరి 1వ తేదీ వరకు హైదరాబాద్ ఎల్బీ నగర్లోని గోటీటీ కళ్యాణ మండపంలో ఘనంగా జరిగాయి. ఈ వేడుకలను ఆర్వీఆర్ టీవీ ప్రత్యక్ష ప్రసారం ద్వారా అందరికీ అందించింది. ఇందులో భాగంగా 4 రోజుల పాటు ఈ కార్యక్రమాలను క్లుప్తంగా ఇప్పుడు మీకు అందిస్తున్నాం. తొలి రోజు గ్రామోత్సవంతో ప్రారంభమైన వార్షికోత్సవ వేడుకల్లో వేద విద్యార్థులకు పరీక్షల నిర్వహణ, విద్యార్థుల ప్రతిభకు పట్టం కట్టే వేదంలోని పనసలతో అంత్యాక్షరి కార్యక్రమాలు నిర్వహించారు. 4వ రోజు కార్యక్రమాల్లో భాగంగా విశేష పూజలు, విద్యార్థులకు పట్టాల ప్రదానం, వేద పండితులకు సన్మానాలు, వేద స్వస్తి కార్యక్రమంతో వేద సంవర్ధని పంచమ వార్షికోత్సవ వేడుకలు ఘనంగా జరిగాయి. ఈ వేడుకలను ఇప్పుడు తిలకిద్దాం. మొదటి రోజు కార్యక్రమాల్లో భాగంగా గ్రామోత్సవంతో ఈ పంచమ వార్షికోత్సవ వేడుకలు ప్రారంభమయ్యాయి. అలాగే తొలి 3 రోజుల పాటు వేద విద్యార్థులకు గణపాఠీల సమక్షంలో పరీక్షలు, नवकपाल इति नवकपालः त्रिवृत इति त्रिवृता एवास्मिन्नो तेजः दधातयतो दशकपाल इति दशकपाल इति दशकपालः विराजेति विराजा एवास्मिन्नो अन्नाद्यमित्यन्नाद्यं दधातयतो एकादशकपाल इति एकादशकपालः दृष्टुभा तस्यते भक्षीय तस्यत इदमोन्मृजे प्राणाय मे वर्चोदा पुच्छसे पवस्वापानाय व्यानाय वाचे वायुरसि प्राणो नाम सवितुराधिपत्ये पानं मेधाश्चक्षुरसि श्रोत्रं नाम धातुराधिपत्य आयुर्मेधारूपमसि वर्णो नाम बृहस्पतिराधिपत्ये प्रजां मेधाऋतमसि सत्यं नामेन्द्रस्याधिपत्ये क्षत्रं मेधा भूतमसि भव्य नाम पितॄणामाधिपत्ये पामोषधीनां सम्प्रियभवते छर्दिस्तोकायतनयाय यच्च वातः प्राणस्तदयमग्निः सम्प्रियः पशुभिर्भवते द्विगुण्डोकायतनयाय पितुम्ब च प्राचेमनुप्रतिशम्प्रेः विद्वान् अग्नेरग्ने पुरो अग्निर्भवेः विश्वा आशादेद्यानो विभाहि ऊर्जन्नो धेहि द्विपदे चतुष्पदे अर्कश्चक्षुष्टदशो सूर्यस्तदयमग्निः धन्यवाद। नमः कात्याय जगत्परेष्ठाय नमः कृतयाय धनवेश्याय नमः पागंतव्याय रजस्याय बारहस्पत्यं चरणनिर्भवते ब्रह्मणा गृहेषति पृष्ठा दक्षिण इन्द्रमेकादशकपालको राजन्यस्य ग्रहाणो दक्षिणादित्यं चरं महिष्ये गृहे थेरं दक्षिणा मानव भवतां यो भ्रातृव्यवान् स्यात् स चित्राया मध्यमा दधीता अवकीर्येव भ्रातृत्यान् ओजोबलमिन्द्रियं वीर्यमात्मन् धत्ते संता ब्राह्मणोऽद्यमा दधीता संतो वै संता
वामज्ञावृषभञ्जगितानं पुनर्जीवानं जनयन्नुपागाम् अस्थोरणागारवद्यानसन्ततिज्ञानना ब्रह्मणा सगुंसराधि पशवो वा एते दिष्टकाश्चिद्याञ्चिद्यामृषाभमुपदधाति मिथुनमावास्य तद्यज्ञकरोति प्रजननाय गौतमो वेद सावित्रं वेदेति सहोवाच ऐषा वागसीति एवमहंसा विग्रह देवानामुत्तमो लोकः दुष्यन्महो बिभ्रति एतावतिह गौतमः यज्ञोपवीतं कृत्वा धूनिपपात नमो नम इति सहोवाच सामन्न अधीति मनीषा अनुष्टुभेत्यनोस्तुभा संहृतमिति संहृतं वीर्यं सह इदं क्षत्रं मित्रवदिति मित्रावत् आर्द्रतान् विद्यार्द्रादहोत्रावरुणेति वित्रावरुणाः रक्षतम् आधिपत्येरित्याधिपत्यैः सम्राट्ति सम्राट् दिशां सह साम्नीति सह साम्नीः सहस्वती ऋतुः हेमन्तः इष्ठदेति वीस्थया पितृ अस्युवाता इत्यपस्युवाताः తొలి రోజు ప్రారంభమైన వార్షికోత్సవ వేడుకల్లో వేద విద్యార్థుల ప్రతిభకు పట్టం కట్టే వేదంలోని పనసలతో అంత్యాక్షరి కార్యక్రమాలు నిర్వహించారు. प्रजापतेराप्त्यै एकयर्चा गृह्णाति एकदैव यजमाने वीर्यं दधाति आश्विनं धूम्रमालभते अश्विनो वै देवानां भिषजौ ताभ्यामेवास्मै भेषजं करोति सारस्वतं मेषं वाग्वै सरस्वती वाचैवैनं भिषज्यति ऐन्द्रमुषभगुंसेन्द्रत्वाय आवपनं महते अस्मिन्नेव लोके प्रतिष्ठते पृच्छामि त्वा परमन्तं पृथिव्या इत्याह वेदिर्वै परान्तः पृथिव्याः वेदिमेवावरुन्धे पृच्छामि त्वा भुवनस्य नाभिमित्याह यज्ञो वै भुवनस्य नाभिः यज्ञमेवावरुन्धे पृच्छामि त्वा वृष्णा अश्वस्य रेत इत्याह सोमो वै वृष्णा अश्वस्य रेतः सोमपीठमेवावरुन्धे पृच्छामि वाचः परमं व्योमेत्याह ब्रह्म वै वाचः परमं व्योम ब्रह्मवर्चसमेवावरुन्धे अपवा एतस्मात् प्राणाः क्रामन्ति यं वै रजत यो वा अस्यान्नश्यति यो निलयते यं वै रजत असौ हरिणी यदृक्को भवतः आभ्यामेवैनमुभजतः परिगृह्णाति वरुणस्य वा अभिषिच्यमानस्यापः इन्द्रियं वीर्यं निरघ्नन् तत्सुवर्णको हिरण्यमभवत् यदृक्वमन्तर्दधाति इन्द्रियस्य वीर्यस्यानिर्घाताय शतमानो भवति शतक्षरः शतायः पुरुषः शतेन्द्रियः आयुष्येवेन्द्रिये प्रतितिष्ठति आयुर्वै हिरण्यम् आयुष्या एवैनमभ्यतिक्षरन्ति तेजो वै हिरण्यं तेजस्या एवैनमभ्यतिक्षरन्ति वर्चो वै हिरण्यं वर्चस्या एवैनमभ्यतिक्षरन्ति अप्रतिष्ठितो वा एष इत्याहुः ऊर्ध्वे समिधा वा दधाति नेद्वस्तोकेतनये रवितारवच्छमितारः अध्रिगोशमीध्वं सुशमिशमीध्वं शमीध्वमध्रिगो अध्रिगुश्चापापश्च उभौ देवानागुंशमितारौ ताविमं पशुगुश्रवैताम्रविद्वागुंसौ यथा यथास्य श्रवणं तथा तथा जुषस्व सप्रथस्तमम् स्यामितो दिवि सोम आसीत् तङ्गायत्र्या हरत् तस्य पर्णमच्छिद्यता तत्पर्णोऽभवत् तत्पर्णस्य पर्णत्वं ब्रह्म वै पर्णः यत्पर्णशाखया वत्सानपाकरोति ब्रह्मणैवैनानपाकरोति गायत्रो वै पर्णः गायत्राः प्रशवः तस्मात् त्रीणि त्रीणि पर्णस्य पलाशानि नकाరంగాని इकाరంగాని न देवताभ्याविष्यते वशीयान् भवति धातुश्च योनौ सुकृतस्य लोकमित्याह सुकृतस्य लोकमित्याह धातुश्च योनौ सुकृतस्य लोक इत्याह अग्निर्वै धाता पुण्यं कर्म सुकृतस्य लोकः अग्निरेवैनां धाता
पुण्ये कर्मणि सुकृतस्य लोके दधाति स्यानं मे सह पत्या करोमीत्यः आत्मनश्च यजमानश्च चाणात्ति सन्त्वाय समायुषा सम्प्रजयेत्यः आशिषमेवैतामाशास्ते पूर्णपात्रे पासुरग्निशोमौ बिभ्रत्या पैत्ताः तीव्रो रसो मधुपृचाम् माया मायिनां विश्वमिन्वत्वे पूर्वीः सन्दधुः पृष्ठबन्धो दिवो नो वृष्टिं मरुतोररीध्वं प्रपिन्वत वृष्णो अश्वस्य धाराः अर्वाङ्गेतेन स्तनयित्वने ह्यपो निषिञ्चन्नसुरः पितानः पिन्वन्त्यपो मरुतः सुदानवः पयो घृतवद् विदथेष्वाभुवः अत्यन्नमिहे विनयन्ति वाजिनमुत्सन्नुहन्ति स्तनयन्तमक्षितम् उदप्रुतो मरुतस्तागो यर्तवृष्टिम् मन्युरेवासदेवः मन्युर्भगो मन्युरेवासदेवः मन्युरहोतावरुणो जातवेदाः मन्युं विषईलते मानु देवयन्तीः पाहि नो मन्यो तपसाश्रमेण त्वमग्ने व्रतभृच्छुचिः देवागुम्मासादया इह अग्ने हव्यायवोढवे व्रतानुबिभ्रद्व्रतपादाभ्यः यजानो देवागुम् अजरः सुवीरः दधद्रत्नानि सुविदानो अग्ने गोपायनो जीवसे जातवेदः चक्षुषो हेते मनसो हेते तं प्रत्नथा पूर्वथा विश्वथेमथा ज्येष्ठता तिम्बरिषदगुं सुवर्विदं प्रतीचीनं वृजनन्दोहसे गिराशुञ्जयन्तमनुया सुवर्धसे उपयाम गृहीतोऽसि मर्काय त्वैषते योनिः प्रजाः पाहि हिरण्यपाणिमूतये सवितारमुपह्वये सचेत्ता देवतापदं वयाम गृहीतोऽसि देवाय त्वा सवित्रे एष्वा आप्तो द्वादशाहो त्रयोदशरात्रस्समानगः एतदहर्यत्प्रायणीयश्चोदयनीयश्चत्र्यतिरात्र भवतत्रे इमे लोका येषान् लोकानामाप्त्या उत्तरोत्तरोज्यायान् भवत्येवम् एषवा आप्तो द्वादशाहो त्रयोदशरात्रस्समानगः एतदहर्यत्प्रायणीयश्चोदयनीयश्चत्र्यतिरात्र भवतत्रे इमे लोका येषान् लोकानामाप्त्या इत्याहुः सैनमेश्वरा प्रदः इति तत्तथा नोपैति प्रयाजानुयाजेष्वेव विभक्तिः कुर्यात् यथा पूर्वमाज्यभागौ स्याताम् एवं पत्नी संयाजाः तद्वैश्वानरवत्प्रजननवत्तरमुपैतीति तृतीयस्यामितो दिवि सोमः आसीत् तं गायत्र्या हरत् तस्य पर्णमच्छिद्यत तत्पर्णोऽभवत् तत्पर्णस्य पर्णत्वं ब्रह्म वै पर्णः यत्पर्णशाखया वत्सानपाकरोति ब्रह्मणैवैनानपाकरोति गाजत्रो वै पर्णः गाजत्राः पशवः तस्मात् त्रीणि त्रीणि पर्णस्य पलाशानि न वैतान्यहानि भवन्ति न वै सुवर्गा लोकाः यदेतान्यः आन्युभयन्ति नवस्वेव तत्सु वर्गेषु लोकेषु सत्रिणः प्रतितिष्ठन्तो यन्ति अग्निष्टोमाः परः सामानः कार्या इत्याहुः अग्निष्टोमसंमितः सुवर्गो लोक इति 12 अग्निष्टोमस्य स्तोत्राणि 12 मासाः संवत्सरः तत्तन्न सूक्ष्यम् उक्त्या एव 17 परः सामानः कार्याः पशवो वा उक्तानि नागसतमित्याह यदा वै वसीयान् भवति नागमगन्निति वैतमाहुः नागमेवैतेन गच्छति ये ग्रहाः पञ्चजनीना इत्याह पञ्चजनानामेवैतेन सूयते अपाकुंवरसमुद्वयसमित्याह अपामेवैतेन रसस्य सूयते सूर्यरश्मिको समाभृतमित्याह शुक्रत्वाय इन्द्रो वृत्रगुं हत्वा देख रहा है विनो मुझे ये चाहिए सिद्धप्पा जी। ले लो।
ठीक है ले लेते हैं। किसी और में कोई आपत्ति? बहुत बढ़िया। सर ये सब कनेक्टेड है। क्या कनेक्शन है? निशाना लगाया तो शिकार पक्का। इस गद्दी की गरिमा इस पर बैठने वाले से होती है। हाय, दिस इज राणा दग्गुबाटी। दिल खुश कर दिया यार विकास। కన్నమీకిలున్నదా ఎన్నగాను రామ భజన కన్నమీకిలున్నదా ఎన్నగాను రామ భజన సన్నోదంతు శ్రీరామ చంద్రుడలచవే మనసా సన్నోదంతు శ్రీరామ చంద్రుడలచవే మనసా కన్న విన్న వారి వేడు పొన్ననేమి ఫలము మనసా రామ భజన కన్నమీకిలున్నదా ఎన్నగాను రామ భజన. ఇక ఆఖరిగా 4వ రోజున విశేష పూజలు, విద్యార్థులకు పట్టాల ప్రదానం, వేద పండితులకు సన్మానాలు, వేద స్వస్తి వంటి కార్యక్రమాలతో వేద సంవర్ధిని పంచమ వార్షికోత్సవ వేడుకలు ఘనంగా ముగిశాయి. మాంగళ్యం తంతునానేన లోకరక్షణ హేతునా కంఠే పద్మాని సుభగే త్వం జీవధరదాం సదం మాంగళ్యధారణ ముహూర్తః సుముహూర్తోస్తు సుముహూర్తకాలే సూర్యాదీనానాం నవానాం గ్రహాణాం అత్యంత ఆనుకూల్యతా ఫలసిద్ధిరస్తు. జై బోలో రాజా రామచంద్ర భగవానుకి, సీతా మహామాయికి, పవన సుత హనుమానుకి, ఏడుకొండలవాడ వెంకటరమణ గోవింద గోవింద. पंचवृत्रहं स्वंबभोवदनेभ्य आदिवाजिगो भद्रा इन्द्रस्य राधजः भोरधज्मन्नदेव्यं महिमानगोरजागुजी स्वेनाहि
वृत्रकोशवसा जघन्थन शत्रुरन्तं विविदद्युधाते అయ్యా ఘన ఘనమన్నారు జ్యా ఇయం ఇయం జ్యా జ్యా यगो समने समनयं ज्या ज्या यगो समने यगो समत्रं पुत्रं बिभृतामुपस्थ उपस्थे बिभृतां पुत्रं पुत्रं बिभृतामुपस्थे बिभृतामुपस्थ उपस्थे बिभृतामुपस्थे उपस्थेत्युपस्थे अपशत्रून् शत्रून् पापशत्रून् विद्यतां विद्यताकुं शत्रून् पापशत्रून् विद्यताम् शत्रून् विद्यतां विद्यतागो शत्रून् शत्रून् विद्यतागो संविधाने संविधाने विद्यतागो शत्रून् शत्रून् विद्यतागो संविधाने विद्यतागो संविधाने संविधाने विद्यतां विद्यतागो संविधाने आत्रि आत्रि संविधाने विद्यतां विद्यतागो संविधाने आत्रि संविधाने आर्नि आर्नि संविधाने संविधाने आर्नि इमे इमे आर्नि संविधाने संविधाने आर्नि इमे संविधाने इति संविधाने आर्नि इमे इमे आर्नि आर्नि इमे विस्फुरन्ति विस्फुरन्ति इमे आर्नि आर्नि इमे विस्फुरन्ति आर्नि इत्यार्नि इमे विस्फुरन्ति विस्फुरन्ति इमे इमे विस्फुरन्ति अमित्रान् अमित्रान् विस्फुरन्ति इमे इमे विस्फुरन्ति अमित्रान् इमे इति मे विस्फुरन्ति अमित्रान् अमित्रान् विस्फुरन्ति विस्फुरन्ति अमित्रान् स्फुरन्ति इति विस्फुरन्ति अमित्रानित्यमित्रान् बह्वीनां पिता पिता बह्वीनां बह्वीनां पिता बहुर्बहुः पिता बह्वीनां बह्वीनां पिता बहुः पिता बहुर्बहुः पिता पिता बहुरस्यास्य बहुः पिता पिता बहुरस्य बहुरस्यास्य बहुरस्य पुत्रः पुत्रो अस्य बहुर्बहुरस्य पुत्रः पुत्रः पुत्रो अस्यास्य पुत्रश्चिष्टा चिष्टा पुत्रो अस्यास्य पुत्रश्चिष्टा पुत्रश्चिष्टा चिष्टा पुत्रः पुत्रश्चिष्टा गृह्णोति गृह्णोति चिष्टा पुत्रः पुत्रश्चिष्टा गृह्णोति चिष्टा गृह्णोति गृह्णोति चिष्टा चिष्टा गृह्णोति समना समना गृह्णोति चिष्टा चिष्टा गृह्णोति समना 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 गृह्णोति गृह्णोति समना भगत्या भगत्य समना गृह्णोति गृह्णोति समना भगत्या समना भगत्या भगत्य समना समना भगत्या भगत्येत्यभगत्या संगा संगा इषुधिरिषुधि संगा प्रतना प्रतना संगा इषुधिरिषुधि संगा प्रतना इषुधिरिषुधिः संगा प्रतना प्रतना संगा संगा प्रतनाश्च प्रतना संगा संगा प्रतनाश्च प्रतनाश्च प्रतनाः प्रतनाश्च सर्वाः सर्वाश्च प्रतनाः प्रतनाश्च सर्वाः सर्वाश्च सर्वाः पृष्ठे पृष्ठे सर्वाश्च सर्वाः पृष्ठे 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 सर्वाः सर्वाः पृष्ठे निनद्धो निनद्धः पृष्ठे सर्वाः सर्वाः भीषूणां महिमानं बनायत महिमानं बनायत बनायत महिमानं महिमानं बनायत मनो मनः बनायत महिमानं महिमानं बनायत मनः दीक्षासि तपसो योनिः तपसि ब्रह्मणो योनिः ब्रह्मासि क्षत्रस्य योनिः ऋतस्य योनिः ऋतमसि भूरारभे श्रद्धां मनसा दीक्षां तपसा भुवनस्याधिपति सर्वे कामाय जमानस्य सन्तु हरिः ओम् వేదారణ్యం శ్రీ వెంకటేశ్వర వేద విద్యాలయం మేనేజింగ్ ట్రస్టీ కోటంరాజు సీతారామ గణపాటి పర్యవేక్షణలో 4 రోజుల పాటు జరిగిన ఈ కార్యక్రమాలను ఆర్వీఆర్ టీవీలో తిలకించారని భావిస్తున్నాం. మీ అభిప్రాయాలను కమెంట్స్ రూపంలో తెలియజేసి ఛానల్ను సబ్స్క్రైబ్ చేసుకోండి. నమస్కారం. Honor Signatus, the biggest gated community in the heart of the city.
spacious 3, 3.5 and 4 BHK apartments at Kukatpalli, High Tech City. For more details, search for Honor Signatus.